हरि ओम। ब्राह्मणोस्य मुखमासीत् बाहुराजन्यः कृतः उरुतदस्य जदवैश्यः पदभ्यागुं शूद्रो अजायत चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायत सोतराद्वायुश्च प्राणश्च मुखा दग्निरजायत नाभ्या आसी दन्तरिक्षगुं शीर्ष्णोर्द्यौः समवर्तत पदभ्याम्भू मिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् जदपुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोष्या सीदाज्यं
ग्रीक्म इदमः सरद्धविः सप्तास्या सन्परिधयस्त्रीः सप्तसमिधः कृताः देवाजदगियन् तन्वाना अवधनन् पुरुखं पशुम् जजनेन जगियेन जगिय एक 3 पढ़ा जगनेन जजनेन जगियेन जदनेन। ठीक है, जजने में पढ़ा जाए जदियेन और जजनेन। हाँ, जजनेन जजनमय जंत देवास तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त जतर पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदध द्रुपमे तीतन्मर्तस्य देवत्वमा जानमगरे वेदाहमे तं पुरुखं महान्तमा
महान्तमा द्वितीयवर्णं तमसः परस्तात् तमेव विदित्वा मृत्यु में तीनान्यः पंथा विद्यते यनाय प्रजापतिश्च रतिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो
विधियातस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यातम् ईषणन्निखाणा मुम्मयिखाण सर्वलोकमयिखाण सर्वलोकं मयिखाण हरि ओम आसुः